अचिरादेव अस्माकम् अतिथयः समागमिष्यन्ति। तदर्थं भवतां कृते भवन्तः उत्थाय तेषां स्वागतं करणीयं। वयमितः सूचयामः, तदर्थं भवन्तः सिद्धाः भवन्तु। अनन्तरं स्वस्थाने उपविश्य यथा निर्देशं भवन्तः अत्र निर्देशः भवति चेत् तत्र ये उपाधि प्राप्तिकर्तारः सन्ति वेदिकाम् आगमिष्यन्ति। Shortly, we all would stand up and welcome our guests of this 4th convocation of National Sanskrit University, Tirupati. The chairperson, Shri N. Gopalaswamy, chief guest, Professor V.R. Panchamukhi, and our Honorable Vice Chancellor, Professor Gullapalli Shri Ramakrishna Murthy. I request you all to be ready and welcome the guests shortly. कुलाधिपतयः कुलपतयः सदस्याः सर्वे अतिथयः आगच्छन्ति। अत्र भवन्तः सर्वे उत्तिष्ठन्तु। तेषां अतिथीनां स्वागतं कुर्वन्तु इति प्रार्थना। I request each of you to stand up in your respective seats and welcome our esteemed guests. सर्वेषां स्वागतं। भवन्तः समागतानां अतिथीनां स्वागतं कुर्वन्तु। I request all of you to stand up and welcome our guests of the 4th महती प्रेक्षागारे चतुर्थे दीक्षान्ते सर्वेषां स्वागतं। इदानीं वेदिकायां कुलाधिपतयः कुलपतयः अस्माकं विश्वपरिषत् सदस्याः सदस्याः सर्वे अतिथयः समागच्छन्ति। सर्वेषां कुर्वन्तु। शोभायात्रायाः आरम्भो जातः। अस्माकं कुलसचिवाः कुलाधिपतयः कुलपतयः सदस्याः विविधपरिषत् सदस्याः समागच्छन्ति। तेषां स्वागतं कुर्वन्तु। ओम नमो वेंकटेशाय। राष्ट्रीय संस्कृत विश्वविद्यालयस्य चतुर्थ दीक्षांत समारोहे भवतां सर्वेषां समेषां स्वागतं करोमि। अस्मिन् दीक्षांत समारोहस्य प्रारम्भे वैदिकं मङ्गलाचरणं विधास्यन्ति वेदविद्वांसः। On behalf of National Sanskrit University, Tirupati, I extend a warm welcome and respectful salutations to all the dignitaries present on and off the dais, esteemed graduates, faculty members, students, and distinguished guests on the occasion of the 4th convocation of National Sanskrit University, Tirupati. We now invite the Vedic scholars to invoke divine blessings through their sacred chants. Om Shri Gurubhyo Namaha. Hare गणानान्त्वा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पत आनः शृण्वन्नोतिभिः श्रीरसादनम् शान्ता साग्निना शान्ता सामे शान्ता शुचगो शमयतु अंतरिक्षगो शान्तं तद्वायुना शान्तं तन्मे शान्तगो शुचगो शमयतु शान्ता सादित्येन शान्ता सामे शान्ता शुचगो शमयतु
पृथिवी शान्तिरन्तरिक्षको शान्तिर्यो शान्तिर्दिशः शान्तिरवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमाः शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तयाः गो शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे च शान्तिं करो शान्तिर्मे अस्तु शान्तिः येह श्रेश्च क्रेश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानिमोत्तिष्ठन्तमनोत्तिष्ठन्तु मामागश्रेश्च क्रेश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाः शिशुः उदायुषा स्वायुषो दोषधीना गोरसेनोत्पद्यन्यस्य सुष्मेणोदस्थामवृता गो अलो तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदशतं जीवेम शरदशतं नन्दाम शरदशतं मोदाम शरदशतं हवाम शरदशतं शृणवाम शरदशतं प्रब्रवाम शरदशतमजीतास्याम शरदशतं योक्य सूर्यं दृशे य उदगान् महतोर्नवात् बिभ्राजमानः शरीरस्य मध्यात् समावृषभो योहिताख्यः सूर्यो विपश्चिन्मनसा पुनातु ब्रह्मण श्रोतन्यसि ब्रह्मण आणीस्थो ब्रह्मण आवपनमसि धारितेयं पृथिवी ब्रह्मण धारितवेदेन महदन्तरिक्षं दिवन्धाधार पृथिवी गोंसदेवाञ्यदहं वेद धारयाणि मामद्वेदोऽधिविश्वसत् मेधामनीषे मा विशत गो समीची भूतस्य भव्यस्यावरुध्ये सर्वमायुरयाणि सर्वमायुरयाणि आभिर्गेद्भिर्यदतो न ऊनमाप्यायय हरिवो वर्धमानः यदा स्तोतृभ्यो महि गोत्रारुजासि भूयिष्ठभाजो अधते स्यामा ब्रह्म प्रावादिष्म तन्नो माहासीत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ सम्प्रति विश्वविद्यालय छात्राः विश्वविद्यालयस्य प्रार्थनां कुर्वन्तु इति। The students of National Sanskrit University will now offer the prayer. गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। यं शैवासमुपासते शिव इति ब्रह्मेति वेदान्तिनो बौद्धा बुद्ध इति प्रमाणपटवः कर्तेति नैयायिकाः अर्हन्नित्यथ जैनशासनरताः कर्मेति मीमांसकाः सोऽयं वो विदधातु वाञ्छितफलम् त्रैलोक्यनाथो हरिः। ईशानां जगतोऽस्य वेङ्कटपतेः विष्णोः परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनीम् पद्मालङ्कृतपाणिपल्लवयुगां
पद्मासनस्तां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम् समस्तजननीं वन्दे चैतन्यस्तन्यदायिनीं श्रेयसीं श्रीनिवासस्य करुणामिव रूपिणीं विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ श्रीमन् कृपाजलनिधे कृतसर्वलोक सर्वज्ञशक्तनतवत्सल सर्वशेषिन् स्वामिन् सुशील सुलभाश्रितपारिजात श्रीवेङ्कटेश चरणो शरणं प्रपद्ये श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् सर्वेऽपि सुखिनः सन्तु सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः सम्प्रति मान्याः कुलाधिपतयः दीक्षान्त समारोहस्य आरम्भोद्घोषणं कुर्वन्तु इति विनिवेद्यन्ते। I request Honorable Chancellor Shri Needamangalam Gopalaswamy, IAS retired Padma Bhushan recipient, to declare the fourth convocation open. अहं राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलाधिपतित्वेन चतुर्थस्य दीक्षान्त समारोहस्य आरम्भम् उद्घोषयामि। इदानीं विश्वविद्यालयस्य कुलपतयः आचार्याः गुल्लपल्ली GSR कृष्णमूर्ति महोदयाः स्वागतभाषणं विश्वविद्यालयस्य प्रगतिनिवेदनं कुर्वन्तु इति विनिवेद्यन्ते। I invite Honorable Vice Chancellor Professor Gullapalli Sri Ramakrishnamurthy to extend a warm welcome to all the dignitaries and invitees present on and off the dais. I request all the students to be seated at the back. I request each one of you to be seated in your seats. वाणीं भजत गैर्वाणीं विश्वविद्यालयस्य अस्य भव्ये चतुर्थे दीक्षान्त समारोहे मुख्यातिथिपदं विभूषयन्तः पद्मश्री बिरुदान्विताः पूर्वतनकुलाधिपतयः आचार्याः वादिराज पञ्चमुखी महोदयाः अस्मिन् समारोहे अध्यक्षनिर्वोढुं समागताः भारत सर्वकार निर्वाचन आयोगस्य अध्यक्षचराः पद्मभूषण बिरुदान्विताः सम्मान्याः विश्वविद्यालयस्य अस्य कुलाधिपतयः श्रीमन्तः नीडामङ्गलं गोपालस्वामिवर्याः कार्यपरिषदः शिक्षापरिषदः वित्तसमितेश्च गणमान्याः सदस्याः समागताः त्रिप्रतिष्ठ विश्वविद्यालयानां कुलपतयः विभिन्नसंस्थानां मान्याः सञ्चालकाः स्वर्णपदकप्रदानाय साहाय्यं कुर्वन्तः वदान्यशेखराः नागरिकाः पत्रकारबान्धवाः प्रेयांशाः छात्राः छात्राश्च एवमेव अस्माकं कार्यपरिषदः सदस्याः मान्याः
अयं विश्वविद्यालयः चतुर्थदीक्षान्तसमारोहं करोति इति तत्र तमसो मा ज्योतिर्गमय इति अस्माकम् आदर्शवाक्यानुसारम् अंधकारात् प्रकाशं दर्शयतां कुलाधिपतीनां मार्गनिर्देशने अनेके कार्यक्रमाः सुचारुसञ्चालिताः। इतोपि अयं विश्वविद्यालयः पुरोगमनं साधयति इति तत्र प्रमाणं राष्ट्रीयमूल्याङ्कनप्रत्यायनपरिषदा नेक् इति संस्थया A+ श्रेण्यां परिगणितः अयं विश्वविद्यालयः। अपि च प्राचीनशास्त्रकाव्यपरम्परायाः सरलीकरणे पञ्चमहाकाव्यानां सरलव्याख्यानं कर्तुं दत्तेन आदेशेन नैके विद्वांसाः तत्र ग्रन्थान् रचितवन्तः। ते च प्रकाशिताश्च विश्वविद्यालयेन। एते ग्रन्थाः पुनः अन्तर्जालमाध्यमेन सर्वेषां कृते सुगमा भवन्तु इति तेषाम् आदेशः। एवमेव येषां दीर्घदृष्ट्या भगवद्रामानुजाचार्यजन्मशतीवर्षमालक्ष्य रामानुजीयसम्प्रदाये दुर्लभपाण्डुलिपीनां सम्पादनं कृत्वा नैके ग्रन्थाः प्रकाशिताः। तेषु सिद्धान्तशिरोमणिः ब्रह्मपदार्थविचारः इति ग्रन्थो आचार्य कायी देवनाथन् महोदयैः सम्पादितो लोकार्पणाय उन्मोचयिष्यते। एवं गुणविशिष्टाः मान्याः कुलाधिपतयः दीक्षान्तसमारोहस्य आध्यक्ष्यं निर्वोढुं समागताः इति तेभ्यः श्री नीडामङ्गलं गोपालस्वामिवर्येभ्यः वाक्पुष्पैः हार्दं हार्दं स्वागतं व्याहरामि। एवमेव अस्माकं कार्यपरिषदः विद्वत्परिषदः वित्तसमितेः कोर्ट् सदस्याः समागतवन्तः इति तानपि स्वागतवचनैः समाराधयामि। मान्यकुलाधिपतीनां प्रसादेन सर्वेषां शिक्षकशिक्षकेतरकर्मचारिणां सहयोगेन इयं संस्था राष्ट्रीयशिक्षानीतिं 2020 NEP 2020 अन्वयीकृत्य 3 वर्षान् यापितवती। तत्र भारतीयज्ञानपरम्पराविषये पुरोगतिं साधयितुं चेन्नैनगरस्थसिद्धान्तज्ञानसंस्था सिद्धान्त नालेड्ज् फौण्डेशन् इति संस्थया पाठ्यप्रणालीं कर्तुं परस्परसदावगाहनसमये MOU मध्ये प्रविष्टा। अस्मिन्नेव क्रमे संस्कृतेन सह कृत्रिममेधायाः सम्बन्धं स्थापयितुं SAI इत्यादि नूतनं पाठ्यक्रमं निर्मातुं सीडाक् बेङ्गलूरु इति संस्थया परामर्शं स्वीकरोति। संस्कृतात् बहिर्गतानां कलानां पुनः सम्बन्धस्थापनार्थं भारतीयसर्वकारस्य संस्कृतिमन्त्रालयस्य सौजन्येन इन्दिरागान्धी राष्ट्रीयकलापरिषदः IGNCA केन्द्रम् अस्मिन् विश्वविद्यालये अचिरादेव उद्घाटितं, यत्र च आन्ध्रप्रदेशस्य उपमुख्यमन्त्री श्री पवनकल्याणः स्वकीयम् अभिनन्दनं कृतवान्। रामायणम् इति संस्थया रामनारायणम् इति संस्थया सह वाल्मीकि रिसर्च् फौण्डेशन् वाल्मीकिशोधकेन्द्रं संस्थाप्य रामायणसम्बन्धिशोधकार्याणि कर्तुं प्रयतते। अनेन विश्वविद्यालयेन शास्त्रपरीक्षायामपि लक्ष्यं पूरयितुं दुरूहग्रन्थानां पङ्क्तिपाठपुरस्सरं मणिद्राविडशास्त्रिमहोदयादीनां सौजन्येन उपदेशत्वे विभिन्नशास्त्रेषु कार्यशालाः सञ्चालिताः। यथा वेदान्ते खण्डनखण्डकाव्ये 10 दिनात्मिका अन्ताराष्ट्रीयसङ्गोष्ठी कार्यशाला प्रचाल्यमाना वर्तते, यत्र च गणपतिभट्टमहोदयाः मार्गदर्शिका भवन्ति। तेषामेव मार्गदर्शने शैवदर्शने शक्तिविशिष्टाद्वैतसिद्धान्ते राष्ट्रीयसङ्गोष्ठी आयोजिता। न केवलं शास्त्रेषु आधुनिकतेलुगुभाषादिषु राष्ट्रीयगोष्ठ्याः अपि सञ्चाल्यन्ते। अचिरादेव 22 दिनाङ्कात् अस्माकं प्रथमकुलपतीनां नावल्पाकं रामानुजताताचार्याणां शाब्दबोधमीमांसाम् अधिकृत्य एकसप्ताहात्मिका राष्ट्रीयकार्यशाला प्रवर्तयिष्यते। सर्वतोमुखविकासाय अनेन अनुष्ठानेन एकलव्यक्रीडामञ्चद्वारा दक्षिणभारतीयधनुर्विद्यादि जानपदक्रीडास्पर्धाः दिग्विजयम् आयोजिताः, यत्र च उत्कलविधानसभायाः अध्यक्षा श्रीमती सुरमा पाठी महोदया आध्यक्षं निरवहत्। शिक्षामन्त्रालयस्य आदेशानुसारम् अस्माकं विश्वविद्यालयेन
केंद्रीय संस्कृत विश्वविद्यालयस्य नवदेवळी श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य च नवशिक्षानीत्यनुसारेण समानपाठ्यक्रमनिर्माणसन्दर्भे परस्परसहयोगविनिमयादि चर्चा विहिता। अस्मिन्नेव सन्दर्भे नेशनल एजुकेशन पॉलिसी 2020 इंटीग्रेशन एंड रिवैटलाइजेशन ऑफ इंडियन नॉलेज सिस्टम्स इति विषये सम्मेलनमपि आयोजितम्। एषमः ज्योतिषशास्त्र विभागेन विश्वविद्यालये पंचांगं शिवबालराम पंचांगं प्रथमं सूर्यसिद्धान्तसारं दुर्गणितरीत्या निर्माय प्रकाश्यते। अस्माकं छात्राः क्रीडारंगे उत्तमस्थानं प्राप्तवन्तः। सांस्कृतिकरंगे वेमभूपाल कलापरिषदा प्रशिक्षिता नाट्यस्पर्धायां ग्लोरी फेस्ट प्रोग्राम मध्ये स्वर्णपदकानि प्राप्तवन्तः। विश्वविद्यालयस्य कल्याणकारी योजनासु प्रथमवारं शैक्षिकरंगे हायर एकेडमिक ग्रेड एवं रूपेण सम्मानेन अध्यापकाः समेधिताः। एवमेव CAS द्वारा अध्यापकाः अधिकसंख्या एवं शिक्षणेतरकर्मचारिणः DPC द्वारा अपि प्रोन्नतिपदं नीताः। अध्यापनरत शिक्षकाणां शोधविषयक शिक्षण कार्यशाला संचालिता। ऋषिहुडि विश्वविद्यालयस्य सहयोगेन अवधान संगम कार्यक्रमाः संचालिताः। तेन दत्तेन प्रशिक्षणेन बालाष्टावधानी भरतः इति कश्चन अवधानी बालः शास्त्रीशिक्षाशास्त्रीछात्रः, उमामहेश्वरः व्याकरणछात्रः, कुमारी अहला ज्योतिषशिक्षाछात्रः, सुब्रह्मण्यं शोधच्छात्रः अष्टावधानं कुर्वन्तः विराजन्ते देशे राष्ट्रे च। इतरे च छात्राः श्रीमद्भगवद्गीता अमरकोशाष्टावधानी इत्यादि ग्रन्थेषु अवधानं कुर्वन्ति। विश्वविद्यालये प्रकाशितानां पुस्तकानाम् अन्तर्जाले समावेशः क्रियते। तिरुमल तिरुपति देवस्थानां सहयोगेन श्री वेंकटेश्वर मातृका परियोजना द्वारा 12,000 मातृकाः स्कैन् द्वारा प्रतिलिपिं कृत्वा अन्तर्जाले स्थापयितुं कार्यक्रमः चलति। 70 बालकेन्द्राणि चाल्यन्ते। सम्पूर्णे तिरुपति क्षेत्रे संस्कृतभाषा संवर्धन केन्द्रेण विश्वविद्यालयेन। NEP 2020 अनुसारं प्राथमिकस्तरे द्वितीयकक्षापर्यन्तं पञ्चवर्षात्मका कक्षाः चालयितुम् एतत् केन्द्रमाध्यमेन प्रस्तावः कृतः। एवमेव प्राक्शास्त्रितः पूर्वमध्यमकक्षायाः चालनाय योजना क्रियते। गत 17 दिनाङ्के शिशूनां वार्षिकोत्सवः कृतः, यत्र च 2,000 छात्राः बालकाः प्रशिक्षिताः। छात्रावास कार्यालयस्य भवननिर्माणं सम्पूर्णं लोकार्पणं कर्तव्यं क्रियते च। ITEP भवनीय ग्रन्थालय भवनं च प्रस्तावार्थं स्थापितं। प्रशासनभवनस्य विस्ताराय सर्वं संसिद्धमस्ति। श्री सत्यसाई वेदप्रतिष्ठान संस्थायाः सहयोगेन अनुपलब्धानां वेदशाखानां ध्वन्यङ्कनेन सह अन्तर्जालस्थापनं कृतम्। एवं रूपेण अस्माकं विश्वविद्यालयः पुङ्खानुपुङ्खतया पुरोभिवृद्धिं गच्छति इति कथने मम अत्यन्तं गर्वः कारणं भवति इति भवतां समक्षं निवेदयामि। अत्र ये समागताः ये च स्वर्णपदकभाजः ये च शोधार्थिनः विद्यावारिधिपाधारिणः भविष्यन्ति। एवमेव स्नातकोत्तरछात्राणां कृते अस्माकं विश्वविद्यालयस्य पक्षतः धन्यवादान् अभिनन्दनानि च क्रियन्ते इति सर्वेषां सहयोगं कामयमानः योगक्षेमावहार्थं भगवन्तं वेङ्कटेश्वरं प्रणम्य विरमामि। श्रीनिवासाय मङ्गलम्। सम्प्रति कुलपति महोदयान अनुरुन्धे कुलाधिपति महोदयानां पुष्पगुच्छेन स्वागतार्थम्। I request Honorable Vice Chancellor GSR Krishnamurthy sir to welcome with a bouquet. विद्यावारिधि शोधोपाधियोग्यानां छात्राणां उपस्थापनं कुर्वन्तु इति शिक्षा संकाय प्रमुखाः आचार्याः यनलता महोदयाः विनिवेद्यन्ते।
I request Professor N. Lata, Dean School of Education, to present the students of Vidya Varidhi in all Shastras to this august gathering. Students are advised to come to the stage from the left, receive the degrees and take right from the stage and to be seated in your respective seats. विद्यावारिधि छात्राः क्रमेण आगत्य प्रमाणपत्रं स्वीकुर्वन्तु इति. It is instructed to all the degree holders to be present till the end of the program. Photographs or movements are strictly prohibited. Refrain from these two. विद्यावारिधि स्नातकाः उत्तिष्ठन्तु. माननीयाः कुलाधिपतयः, अहं भवतां समक्षं पंचसप्ततिः सोदोपाधिधारिणः विद्यावारिधि इत्युपाधिधारिणः उपस्थापयामि. एतैः यथाविधि आगम ज्योतिष धर्मशास्त्र पुराणेतिहास अद्वैत वेदांत विशिष्टाद्वैत वेदांत व्याकरण शिक्षाशास्त्र साहित्य शाब्दबोध न्याय मीमांसा शास्त्र विषयेषु विभिन्न आचार्याणां मार्गदर्शने शोधकार्यं निर्वर्त्य शोधप्रबन्धंश्च उपस्थाप्य परीक्षाद्वारा स्वीया विद्यावारिधिः इत्युपाधेः योग्यता सम्पादिता. प्रार्थये विद्यावारिधिः इति उपाधि प्रदानेन एतान् सभाजयन्तु अत्र भवन्तो भवन्तः इति. अहं तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलाधिपतित्वेन पूर्वनिर्दिष्टेषु विषयेषु स्वयोग्यताम् अवाप्य विद्यावारिधिः इत्युपाधेये सुयोग्यं भवतः अनुमन्ये अनुरन्दे च भवतः आजीवनम् अस्य उपाधेः योग्यतां संवर्धयेयुः इति. क्रमशः उपाधि स्वीकर्तारः नामानि वदामि. मिस ज्योतिश्री सिंह महापात्रा, प्रोफेसर ए श्रीपाद भट्ट, मिस हरप्रिया पात्रा, डॉक्टर भरत भूषण रथ. वेट कुर्वन्तु మీరు ఇక్కడ చెప్పండి. सर्वे करताडनं कुर्वन्तु. बलराम, मिस्टर बलराम प्रधान, प्रोफेसर टीवी राघवाचार्युलु, मिस्टर चंदन पॉल, डॉक्टर एल सीताराम शर्मा, मिस स्वप्ना पंजा, स्वप्ना पंजा अस्ति वा नास्ति वा? स्वप्ना पंजा వచ్చిందా లేదా? నాగతావా? రైట్. स्वप्ना पंजा, प्रोफेसर के कादंबिनी, मिस्टर जे हरिनारायण, प्रोफेसर जी श्रीधर, कंप्यूटर साइंस, मिस्टर के समकीर्ति, प्रोफेसर जे रमाश्री, मिस्टर देवाशीष सर, प्रोफेसर सत्यनारायण आचार्य, प्रोफेसर KCS लोकेश्वर, डॉक्टर डी ज्योति, मिस्टर लोकनाथ सतपति, प्रोफेसर VS विष्णु भट्टाचार्युलु,
Mr. Rohit Kumar Tiwari, Dr. T.S.R. Narayanan. Mr. Vivekananda Lakshman. Mr. V.J. Parvati, Professor K. Ganapati Bhatt, Margadarshakah. Mr. Rajendra Chintamani Jain, Professor R. Sadashivamurthy, Margadarshane. Mr. Govindarajulu Kolusu, Professor C.H.P. Satyanarayana. Mr. Govindarajulu Kolusu, Professor C.H.P. Satyanarayana, मार्गदर्शकाः एवं मिस यदुश्री केपी प्रोफेसर आर सदाशिवमूर्ति मार्गदर्शकाः विद्यावारिधि उपाधिभाजः सर्वेपि पादरक्षां परित्यज्य वेदिकायां प्रविशन्तु. Please leave your footwear outside and then come to the stage. This is instructed to all the degree holders here. Next stage. यदुश्री उत्तवती नेक्स्ट मिस्टर सी चिंता चैतन्य किरण डॉक्टर सी एच नागराजु मार्गदर्शकः मिस सर्बाजय शाश्वती प्रोफेसर आर के ठाकुर मार्गदर्शकः मिस्टर अपु कृष्णा प्रोफेसर कृष्णेश्वर झा मार्गदर्शकः मिस्टर श्रीधर नायक प्रोफेसर के.ई. देवनाथन मार्गदर्शकः मिस्टर श्रीहरि शिवराम दायगुडे प्रोफेसर के. गणपति भट्ट मार्गदर्शकः मिस्टर प्रशांत पी.एस. प्रोफेसर वी. विन्नीकृष्णन नंब्याद्रि मार्गदर्शकः मिस्टर वेद प्रकाश जोशी प्रोफेसर के. राजगोपालन मार्गदर्शकः मिस अनिंदिता नंदी डॉक्टर ओजीपी कल्याण शास्त्री मार्गदर्शकः मिस्टर ए श्रीनिवास शर्मा प्रोफेसर ए श्रीपाद भट्ट मार्गदर्शकः मिस्टर शाजिन मोहम्मद ताजुद्दीन प्रोफेसर ओ एस रामलाला शर्मा मार्गदर्शकः मिस्टर जोगेश्वर दास प्रोफेसर गे गणपति भट्ट मार्गदर्शकः मिस सुता पक्कर प्रोफेसर के. गणपति भट्ट मार्गदर्शकः
मिस्टर सुमंता भास्कर, प्रोफेसर पंकज कुमार व्यास मार्गदर्शकः। मिस्टर पद्म प्रशांत एम, प्रोफेसर ए सच्चिदानंदमूर्ति मार्गदर्शकः। मिस्टर तरुण शेठ, प्रोफेसर ए सच्चिदानंदमूर्ति मार्गदर्शकः। मिस्टर सुनील और प्रोफेसर सी राघवन मार्गदर्शकः। मिस्टर राहुल कुमार शर्मा, डॉक्टर डी ज्योति मार्गदर्शकः। मिस सुचित्रा साहू, डॉक्टर प्रदीप कुमार बाग मार्गदर्शकः। मिस प्रियंका महाराणा, डॉक्टर भरतभूषण रथ मार्गदर्शकः। मिस्टर निराकार समंतराय, डॉक्टर परमित पंडा मार्गदर्शकः। मार्गदर्शिका सॉरी। मिस एसपी तेजस्वी, प्रोफेसर के गणपति भट्ट मार्गदर्शकः। मिस्टर चिन्मय मिश्रा, प्रोफेसर प्रहलादार जोशी मार्गदर्शकः। मिस्टर प्रदीप सिंह, प्रोफेसर रजनीकांत शुक्ला मार्गदर्शकः। पुनरपि विज्ञापनं विद्यते। काचित् सूचना, सर्वेपि उपाधिभाजः स्वस्थानेषु उपविशन्तु, बहिः मा गच्छन्तु। कृपया स्वस्वस्थानेषु उपविशन्तु। मिस्टर कोटाचारी मामिल्लपल्ली, प्रोफेसर आर के ठागूर मार्गदर्शकः। मिस्टर कोंकण दास, डॉक्टर राजेश मीना मार्गदर्शकः। वेट रे। मिस सुप्रिया राउत, प्रोफेसर के विश्वनाथ मार्गदर्शकः। मिस्टर सत्यजीत पंडा, डॉक्टर निरंजन मिश्रा मार्गदर्शकः। मिस श्रुति पीएम, प्रोफेसर सी रंगनाथन मार्गदर्शकः।
मिस महेश्वरी हुल्लूर, प्रोफेसर के सतीशा मार्गदर्शकः। मिस स्वाति ईश्वर लोड, प्रोफेसर शिवराम और भट्ट मार्गदर्शकः। मिस्टर रमेश मालाकर, मिस्टर रमेश मालाकर, डॉक्टर NRR ताताचार्य मार्गदर्शकः। मिस्टर गणेश्वर महंता, प्रोफेसर S सत्यनारायण आचार्य मार्गदर्शकः। मिस वीणा चंद्रन, प्रोफेसर के गणपति भट्ट मार्गदर्शकः। मिस्टर सदानंद दास, प्रोफेसर के सतीशा मार्गदर्शकः। मिस्टर शिबा प्रसाद पति, प्रोफेसर के सतीशा मार्गदर्शकः। मिस्टर सूर्यकांत बेहरा, मिस्टर सूर्यकांत बेहरा, डॉक्टर ज्ञान रंजन पंडा मार्गदर्शकः। मिस अप्पन्ना रमादेवी, डॉक्टर OGP कल्याण शास्त्री मार्गदर्शकः। मिस गीता रानी बारक, प्रोफेसर राधा गोविंद त्रिपाठी मार्गदर्शकः। मिस्टर कोंडूरू हरिबाबू, प्रोफेसर V पुरंदर रेड्डी मार्गदर्शकः। मिस जयश्री पंडा, आचार्य के कादम्बिनी मार्गदर्शिका। मिस्टर तनिगडपा केशवराव, प्रोफेसर R राधा गोविंद त्रिपाठी मार्गदर्शकः। मिस्टर प्लवन मिश्रा, डॉक्टर परमिता पंडा मार्गदर्शिका।
मिस्टर रघुवीर गोस्वामी, डॉक्टर OGP कल्याण शास्त्री मार्गदर्शकः। मिस्टर बप्पा राजवंशी, प्रोफेसर GSR कृष्णमूर्ति मान्याः तेषां मार्गदर्शने। मिस्टर मुरली श्याम H, प्रोफेसर प्रह्लादार जोशी, अधुनातन कुलपतयः भास्कर वर्मा विश्वविद्यालयस्य कुलपतयः प्रोफेसर प्रह्लादार जोशी। मिस्टर मिलन माझी, प्रोफेसर प्रह्लादार जोशी महोदयः एवं मार्गदर्शकरूपेण। मिस्टर तनुज विष्णुवर्धन, प्रोफेसर C रंगनाथन मार्गदर्शकः। प्रोफेसर C राघवन मार्गदर्शकः। प्रोफेसर C राघवन मार्गदर्शकः। मिस वनजा तनया नायक, डॉक्टर परमिता पंडा मार्गदर्शिका। मिस्टर तरुण मंडल, प्रोफेसर सत्यनारायण आचार्य मार्गदर्शकः। मिस्टर नलिनाक्षा पंडा, प्रोफेसर सत्यनारायण आचार्य मार्गदर्शकः। मिस्टर गुरुपाद राय, प्रोफेसर C रंगनाथन मार्गदर्शकः। मिस मधुमिता साहू, डॉक्टर परमिता पंडा मार्गदर्शिका। मिस्टर आशुतोष मोहंती, डॉक्टर सुधांशु शेखर महापात्रा मार्गदर्शकः। मिस मनोरमा सान, डॉक्टर MG नंदनराव मार्गदर्शकः। शोधछात्राः सर्वेपि स्वकीय आसन्देषु उपविशन्तु। कृपया इतस्ततः मा भ्रमन्तु। यावत्पर्यन्तं कार्यक्रमस्य समाप्तिः न गच्छति तावत्पर्यन्तं कृपया स्वकीय स्थानेषु उपविशन्तु। शोधछात्राः सर्वेपि उपविशन्तु। मिस्टर अनूप KR लायक, प्रोफेसर राधा गोविंद त्रिपाठी मार्गदर्शकः। मिस अन्नपूर्णा कर, डॉक्टर संतोष माझी मार्गदर्शकः। मिस्टर अभिजित साहा, डॉक्टर संतोष माझी मार्गदर्शकः। मिस्टर वीरेंद्र कुमार, वीरेंद्र कुमार सीरियल नंबर 15 मिस्टर गोविंदराजुलु कोलुसु, प्रोफेसर CHB सत्यनारायण। ఇది లాస్ట్ వీరేంద్ర కదా వీరేంద్ర కుమార్
वीरेंद्र कुमार TSR नारायणन मार्गदर्शकः अहं प्रार्थये कुलाधिपतीन् एते शोधोपधारिणां कृते भवन्तः अनुमोदयन्तु इति. I request Honorable Chancellor Shri Needamangalam Gopalaswamy to confer the degrees of Vidyavaridhi. आचार्य शिक्षाचार्योपाधियोग्यानां छात्राणाम् उपस्थापनं कुर्वन्तु इति दर्शन संकाय प्रमुखा आचार्याः VS विष्णुभट्टाचार्युलु महोदयाः विनिवेद्यन्ते. I request Professor V.S. Vishnu Bhattacharyalu, Dean School of Darshanas, to present the students of Acharya and Shikshacharya to this august gathering. I request all the Shikshacharya, Acharya students to raise from your seats. All the Shikshacharya and Acharya students, please raise from your seats. आचार्य MA MSc MA IMT शिक्षाचार्य स्नातकाः उत्तिष्ठन्तु. माननीयाः कुलाधिपतयः, अहं भवतां समक्षं 44,000 आचार्य शिक्षाचार्य स्नातकान् उपस्थापयामि. एतैः न्याय व्याकरण ज्योतिष साहित्य शास्त्रादि विषयेषु परीक्षा द्वारा आत्मनः आचार्य MA शाब्दबोधे, MSc संगणक विज्ञाने, MSc योगे, MA हिंदी, MA IMT शिक्षाचार्य इत्युपाधीनां योग्यता संपादिता. प्रार्थये तत्तत् शास्त्रेषु आचार्य MA शाब्दबोधे, MSc संगणक विज्ञाने, MSc योगे, MA हिंदी, MA IMT शिक्षाचार्य इत्युपाधि प्रदानेन एतान् सभाजयन्तु अत्र भवन्तो भवन्त इति. I request Honorable Chancellor Shri Needamangalam Gopalaswamy to confer the degrees of Acharya and Shikshacharya. अहं तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलाधिपतित्वेन आचार्यः MA शाब्दबोधे, MSc संगणक विज्ञाने, MSc योगे, MA हिंदी, MAASMT शिक्षाचार्य इत्युपाधये भवतः अनुमन्ये अनुरन्दे च यत् भवन्तः आजीवनम् अस्य उपाधेः योग्यतां संवर्धयेयुः इति. आचार्य शिक्षाचार्य स्नातकाः उपविशन्तु. शास्त्री शिक्षा शास्त्री उपाधियोग्यानां छात्राणाम् उपस्थापनं कुर्वन्तु इति वेद वेदांग संकाय प्रमुखाः आचार्य कृष्णेश्वर झा महोदयाः विनिवेद्यते. I request Professor Krishneshwar Jha, Dean School of Veda Vedangas, to present the students of Shastri and Shiksha Shastri to this gathering. I request all the Shastri and Shiksha Shastri students to raise from your seats. शास्त्री शिक्षा शास्त्री स्नातका उत्तिष्ठन्तु. माननीय कुलाधिपतय, अहं भवतां समक्षं 59 अधिक 200 संख्यकान् 259 शास्त्री शिक्षा शास्त्री स्नातकान् उपस्थापयामि. एतैः न्याय व्याकरण ज्योतिष वेदांत साहित्यादि शास्त्र विषयेषु परीक्षा द्वारा आत्मनः शास्त्री BSc शिक्षा शास्त्री इति उपाधि योग्यता संपादिता. प्रार्थये तत्तत् शास्त्रेषु शास्त्री BSc शिक्षा शास्त्री इति उपाधि प्रदानेन एतान् सभाजयन्तु अत्र भवन्तो भवन्त इति. I request Honorable Chancellor Shri Needamangalam Gopalaswamy to confer the degrees of Shastri and Shiksha Shastri. अहं तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालयस्य
कुलाधिपतित्वेन शास्त्री BA BSc शिक्षाशास्त्री उपाधेये भवतः अनुमन्ये अनुरन्दे च यद् भवन्तः आजीवनम् अस्य उपाधेः योग्यतां संवर्धयेयुः इति। शास्त्री BA BSc शिक्षाशास्त्री इति उपाधि स्नातकाः उपविशन्तु। धन्यवाद। स्नातकोत्तर डिप्लोमा प्रमाणपत्र पाठ्यकोपाधीनां छात्राणाम् उपस्थापनं कुर्वन्तु इति साहित्य संस्कृति संकाय प्रमुखः आचार्यः सत्यनारायणाचार्य महोदयः विनिवेद्यते। I request Professor Satyanarayana Acharya, Dean School of Sahitya and Samskriti, to present the students of PG Diploma, Diploma and Certificate programs to this gathering. I request all the students of PG Diploma, Diploma and Certificate programs to raise from your seats. स्नातकोत्तर डिप्लोमा स्नातकाः उत्तिष्ठन्तु। माननीयाः कुलाधिपतयः, अहं भवतां समक्षं 80 संख्यकान् स्नातकान् उपस्थापयामि। एतैः विविधेषु विषयेषु परीक्षाद्वारा आत्मनः स्नातकोत्तर डिप्लोमा प्रमाणपत्रम् इति उपाधिर्योग्यता सम्पादिता। प्रार्थये तत्तत्शास्त्रेषु स्नातकोत्तर डिप्लोमा प्रमाणपत्रम् इति उपाधि प्रदानेन एतान् सभादयन्तु अत्र भवन्त इति। I request Honorable Chancellor Shri N. Gopalaswamy to confer the degrees of PG Diploma, Diploma and Certificate programs. अहं तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलाधिपतित्वेन स्नातकोत्तर डिप्लोमा प्रमाणपत्र इत्युपाधेये भवतः अनुमन्ये अनुरन्दे च यद् भवन्तः आजीवनम् अस्य उपाधेः योग्यतां संवर्धयेयुः इति। स्नातकोत्तर डिप्लोमा स्नातकाः उपविशन्तु। मुख्यातिथीनां परिचयं कुर्वन्तु इति आचार्याः रजनीकांत शुक्ल महोदयाः सम्प्रार्थ्यन्ते। I invite Professor Rajnikant Shukla, Dean Academic Affairs, to introduce the esteemed chief guest to this distinguished gathering. अद्य चतुर्थ दीक्षांत समारोहस्य विश्व प्रसिद्धाः विद्वांसः मुख्यातिथिरूपेण अत्र समाहूताः। आचार्याः डॉक्टर VR पंचमुखी महोदयाः अस्माकं विश्वविद्यालयस्य कुलाधिपतेः आसन्। अर्थशास्त्रे संस्कृते च महान्तः विद्वांसः इमे अस्य विश्वविद्यालयस्य समुन्नते सदा प्रयत्नमानाः इति आमोदस्य विषयः। इदानीं भारतसर्वकारस्य पद्मश्री इति उपाधिप्राप्ते एतेषां महोदयानां चयनं जातं, तद् विश्वविद्यालयस्य गौरवाय इति। संस्कृतविज्ञानयोः सम्बन्धविषये अन्ताराष्ट्रीय स्तरे अस्य विश्वविद्यालयस्य विविधाः परियोजनाः तेषां मार्गदर्शने आसन्। एते महोदयाः आभासीय पटलमाध्यमेन अस्माकं पुरतः दीक्षान्तभाषणं विधास्यन्ति। सम्प्रति मान्याः मुख्यातिथयः डॉक्टर VR पंचमुखी महाभागाः दीक्षान्तभाषणेन अस्मान् अनुगृह्य। We are truly honored and privileged to have Dr. VR Panchamuki as our esteemed chief guest of this program. Sir, I sincerely request you to deliver the convocation address, sharing your thought-provoking insights and profound experiences with this august gathering. मित्याः कार्यनिर्वाहक मुख्यस्थ मायामे परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करणी तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजतां कल्पवृक्षाय नमतां कामधेनवे आपादमौलिपर्यन्तं गुरूणाम् आकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। दुर्वादिध्वान्तरवे वैष्णवेन्दीवरेन्दवे श्री राघवेन्द्र गुरवे नमो अत्यंत दयालवे। अद्य महान् सन्तोषः सञ्जायते। मम राष्ट्रीय संस्कृत विश्वविद्यालयस्य दीक्षान्त समारोहे मुख्य अतिथित्वेन आमन्त्रितः अत्र आधुनिक यन्त्रद्वारा वीडियो कान्फरेन्स् कर्तुम् उद्युक्तोऽस्मि। प्रप्रथमं तावत् मान्यमान्याः संस्कृत प्रचार कार्यक्रमेषु कृतभूरि परिश्रमाः सर्वकारस्य सर्वोच्च स्थानेषु
अनेकेषु कृतभूरिपरिश्रमः प्रसिद्ध यशसः अत्यन्तं मानवीय अंतःकरणस्वभावाः अस्माकं प्रियमित्रवर्याः गोपालस्वामी कुलाधिपतिस्थानम् अलङ्कुर्वाणाः श्री गोपालस्वामी महाभागाः भवद्भ्यः सप्रश्रयं प्रणामान् निवेदयामि। तदनन्तरम् अस्य विद्यालयस्य कुलपतिस्थानम् अलङ्कुर्वाणः GSR कृष्णमूर्ति महाभागाः अत्र उपस्थिताः संस्कृताभिमानिनः अनेके जनाः तिरुमल तिरुपति देवस्थानं समित्याः कार्यनिर्वाहक मुख्यस्थाः राष्ट्रीय संस्कृत विश्वविद्यालयस्य सदस्याः पुण्यक्षेत्रभूत तिरुपतिस्थाः अस्माकं मित्रवर्याः सर्वान् प्रणम्य यत्किञ्चित् मम विचारान् पुरतः स्थापयितुम् उद्युक्तोऽस्मि। प्रप्रथमं तावत् अत्यन्तं खेदम् अनुभवामि यत् मम आरोग्यनिमित्तम् अहं बेङ्गलूरु प्रति आगतोऽस्मि अपि तिरुपतिक्षेत्रं प्रति आगन्तुं न अपारयम्। GSR कृष्णमूर्ति महाभागेभ्यः निवेदितवान्। कृपया सूचितवन्तः यत् भवताम् उपन्यासं वीडियो द्वारा अथवा ऑडियो द्वारा प्रेषयतु इति। तिरुपति राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलाधिपतिस्थानम् अहं 10 वर्षाणि यावत् कार्यं कृतवान् इति महान्तं सन्तोषम् अनुभवामि। तत्र दीक्षान्तसमारोहस्य कृते मुख्य अतिथिरूपेण माम् अधुना आमन्त्रितवन्तः। मम अधुनैव सर्वकारेण केंद्र सर्वकारेण पद्मश्री प्रशस्तिना अहं भूषितः सम्मानितः आनन्दम् अनुभवामि। तत्र अहं स्पष्टतया उद्घोषितुम् अभिलषामि यत् तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठमिति पूर्वमासीत्, अधुना राष्ट्रीय संस्कृत विश्वविद्यालयः यत् वर्तते केन्द्रीय संस्कृत विश्वविद्यालयः। तत्र यानि कार्याणि मया कृतानि तेषां रोल् तेषाम् उपस्थितिः मम पद्मश्री प्रशस्ति कृते कारणम् अभूत् इति अहं भावयामि। अत्र विद्यापीठे आगमनानन्तरं विशेषरीत्या संस्कृतम् अधिकृत्य इंडोलॉजी भारतीय तत्त्वज्ञानम् अधिकृत्य माध्वतत्त्वज्ञानम् अधिकृत्य अनेकानि कार्याणि कृतानि। तत्र प्रथमं तावत् द्वैतवेदान्तविभागः मया प्रप्रथमं विश्वविद्यालयस्तरे प्रारब्धः। तत्र बहु विरोधः आसीत्। कुतः अद्वैतविभागः वर्तते, विशिष्टाद्वैतविभागः वर्तते। मया वादः कृतः। ते तत्र द्वैतमतस्य खण्डनं क्रियते। बहुभिः ज्ञातव्यं द्वैतमतं किमिति, मध्वाचार्याणां मतं किमिति। अतः द्वैतवेदान्तविभागः आवश्यकः इति तत्र प्रारब्धः। तथा च संस्कृत साइंस एग्जिबिशन इति अस्माकं विद्यापीठमासीत्। तदानीन्तनकाले विश्वविद्यालये प्रारब्धमासीत्। तत् विश्वविद्यालयस्य फ्लैगशिप अभूत्। तथा च संस्कृत इति संस्कृत नेटवर्किंग ऑफ संस्कृत इंस्टिट्यूशन्स इति नूतनकार्यक्रमः सञ्जातः। अस्माभिः तदानीन्तनकाले A+ ग्रेड UGC द्वारा NAAC NAC द्वारा मानित विश्वविद्यालयस्य कृते A+ ग्रेड प्रप्रथमतया प्राप्तम्। अहं तदानीन्तन कुलपतिं D. प्रह्लादाचार्य महाभागान् एते अधुना व्यासराय मठस्य मठाधीशाः सञ्जाताः वर्तन्ते, तान् स्मरामि। ते अपि बहु कार्यं कृतवन्तः अस्माकं विचारान् अनुसृत्य। इति संस्कृत इति नेटवर्किंग अमंग संस्कृत इंस्टिट्यूशन्स इति संस्कृत एंड साइंस एग्जिबिशन इति तथा च पैलियोग्राफी ऑफ संस्कृत लैंग्वेज इत्यादि अनेक नूतन कार्यक्रमाः सञ्जाताः। दिल्लीतः अहं दिल्ली नगरे आसम्। बहुरीत्या धनसङ्ग्रहं कृत्वा अनेकानि नूतनानि भवनानि निर्मितानि, एडमिनिस्ट्रेटिव् बिल्डिंग वा भवतु, अनन्तरम् अनेक
बिल्डिङ्ग्स् सञ्जातानि मम काले इति कथयन्ति। तदानीन्तनकालः विश्वविद्यालयस्य कृते विद्यापीठस्य कृते सुवर्णकालः एव वर्तते इति अधुनापि तत्रत्य तदानीन्तनजनाः स्मरन्ति कथयन्ति। अतः अहं पद्मश्री अवार्ड् कृते मम विश्वविद्यालयं स्मरामि। कार्तज्ञपूर्वकं प्रणामान् तदानीन्तन विश्वविद्यालयस्य सर्वान् जनान् अधिकृत्य अहं निवेदयितुम् अभिलषामि। परन्तु सर्वस्यापि कालः आगच्छति चेत् फलं प्राप्यते। अधुना अत्र गत 12 वर्षेभ्यः अहम् अत्रैव मन्त्रालयक्षेत्रे वानप्रस्थाश्रमरीत्या अहं वसन् अस्मि। अत्रत्य विद्यापीठस्य कुलपतित्वेन मां स्वामिपादाः आमन्त्रणं कृतवन्तः। अत्र आगत्य किञ्चित् नूतनकार्याणि कर्तुं प्रयत्नं कृतवान् इति अहं कथयितुम् अभिलषामि। परन्तु इयं पद्मश्रीप्राप्तिः श्रीराघवेन्द्रस्वामिनाम् अनुग्रहविशेषः एव। तत्रत्य स्वामिनां श्री सुबुधेन्द्रतीर्थस्वामिनाम् अनुग्रहविशेषः एव इति स्मरामि। संस्कृतस्य विषये कानिचन विचारान् उपस्थापयितुम् उत्सहे। संस्कृतं तावत् यावत् वर्धितव्यं, संस्कृतस्य उपादेयता तावत् वर्धितव्या तावत् न सञ्जातम् इति खेदम् अनुभवामः। संस्कृत कमिशन् प्रथम कमिशन् 1948 मध्ये एव सञ्जातं, 48 या 50। अनन्तरम् अधुना गत 10 वर्षेभ्यः पूर्वं सेकेण्ड् कमिशन् अपि सञ्जातं। परन्तु ते रेकमेण्डेशन्स् आसन्, ते सर्वेपि अधुनापि कार्यरूपेण आगताः। अहं कर्नाटक संस्कृतविश्वविद्यालये दीक्षान्तसमारोहे कथितवान्। ये रेकमेण्डेशन्स् तत्र अधुनापि न व्यवहारीकृताः, तेषां सङ्ग्रहं कृत्वा व्यवहारीकरणम् अवश्यं करणीयम् इति। तत्तु एकम्। अत्र संस्कृतस्य प्रचारार्थं प्रप्रथमं संस्कृतेन ये प्रतिपादिताः विषयाः वर्तन्ते ते कथम् आधुनिकजीवने अपि उपयोगिनः भवन्ति इति अवश्यं प्रतिपादितव्यं। केवलं संस्कृतं मोक्षाय तत्त्वज्ञानप्रचाराय भगवतः विषयम् अधिकृत्य वर्तन्ते इति प्रतिपादने जनाः तत्र अनुरक्ताः न भवेयुः। अतः मया बहुवारं भगवद्गीता एंड मैनेजमेंट इति विषयम् अधिकृत्य प्रतिपादयन् अस्मि। तिरुपति क्षेत्रे SVBC चैनल मध्ये मया 80 उपन्यासाः दत्ताः, संस्कृत एंड इट्स रेलेवेंस इन कॉन्टेम्पोररी लाइफ। तत्र इदमेव प्रतिपाद्यते यत् संस्कृत एकं निर्वहणशास्त्रस्य विभागः एव, मैनेजिंग oneself। तथा च संस्कृते यत् कर्तव्यविषये प्रतिपादितं वर्तते, कुरुभुङ्क्षु च कर्म निजं नेतं हरिपादविनम्रधिया सततमिति मध्वाचार्याः उद्घोषयन् भगवद्गीतायामपि स्वधर्मे निधनं श्रेयः परधर्मो भयावहः इति। तथा च कर्तव्यम् अवश्यं करणीयम् इति विषये अनेकाः विचाराः प्रतिपादिताः वर्तन्ते। एवं संस्कृतम् आधुनिकप्रपञ्चे नित्यजीवने कथम् उपयुक्तम् इति। अधुना एकं पुस्तकं वर्तते, मीमांसा रूल्स् ऑफ इंटरप्रिटेशन इति, मार्कण्डेयकर्तृ महाभागानां। तथा च तत्र KL सर्कार इति 1930 मध्ये ते प्रतिपादितवन्तः कथं पूर्वमीमांसा न्यायाः न्यायशास्त्रे न्यायनिर्णयं कर्तुम् उपयुक्ताः भवन्ति इति। एकद्वे उदाहरणानि प्रदाय विरमामि। अतिदेशन्यायः इति वर्तते। नाम एकः न्यायः एकस्मिन् प्रसङ्गे उपपादितः, अन्यस्मिन् प्रसङ्गे तत्र तादृश न्यायस्य उल्लेखः न भवति, परन्तु प्रसङ्गयोः
सामान्यत्वे सति उल्लेखे न कृते अपि तत्रापि तस्य न्यायस्य उपयोगः भवति इति प्रतिपाद्यते। तयैव अतिदेशन्यायः। प्रकृतियज्ञे ये नियमाः प्रतिपादिताः ते विकृतियज्ञस्य प्रसंगेषु न सन्ति, परन्तु विकृतियज्ञस्यापि समानत्वात् तदानीन्तनकाले विकृतियज्ञस्य विषये अपि प्रकृतियज्ञनियमाः अन्वितव्याः इति अतिदेशन्यायस्य। एवं मार्कण्डेयकर्दूमहाभागाः एकस्मिन् समये प्रमोशन् विषयः आगच्छति, शीर्षकाणां प्रमोशन्। तत्र न्यायः कः ज्येष्ठतमः ज्येष्ठतरः इति विषये स्पष्टतया न्यायः न वर्तते, रूल् न वर्तते, परन्तु क्लार्क्स् प्रमोशन् विषये स्पष्टतया कथितं वर्तते। यदि द्वौ पुरुषौ एकस्मिन्नेव समये नियुक्तौ तथा च कः तत्र ज्येष्ठतरः इति समान क्वालिफिकेशन्स् वन्तौ आस्तां, कस्य ज्येष्ठतरत्वं ग्रहीतव्यम् इति विषये तत्र उल्लेखः न वर्तते। तत्र परन्तु क्लार्क्स् विषये प्रतिपादितं वर्तते, यः वयसा ज्येष्ठः सः ज्येष्ठतरः इति नियुक्तव्यमिति। परन्तु शिक्षकाणां प्रमोशन् विषये एतत्तु न कथितं, परन्तु मार्कण्डेयकर्दूमहाभागाः तत्र प्रतिपादितवन्तः यत् तन्न्यायम् अतिदेशन्यायेन अत्रापि अन्वितव्यम् इति गृहीत्वा तत्र यः वयसा ज्येष्ठः वर्तते तत्कृते प्रमोशन् विषये निर्णयं प्रदास्यन्ति। एवमेव लक्षणा इति गुरुप्रधानन्यायः इति अनेकाः न्यायाः समग्र केएल् सर्कार् महोदयानाम् उपन्यासाः 1930s मध्ये प्रदत्ताः एतादृशन्यायानां सङ्ग्रहं प्रतिपादयति, प्रतिष्ठापयति। एवं रीत्या यथा भगवद्गीता निर्वहणशास्त्रस्य मैनेजिंग वनसेल्फ विषयम् अधिकृत्य प्रतिपादनं करोति, एवमेव मीमांसा पूर्वमीमांसा न्यायाः आधुनिकजीवने अपि उपयुक्ताः सन्ति इति विषयम् अधिकृत्य अस्माभिः प्रतिष्ठापितव्यं, तथा च अनेकेभ्यः तद्विषये उपपादनं करणीयम्। एतादृशरीत्या संस्कृते ये विषयाः वर्तन्ते ते अधुनातनजीवनस्य कृते कथम् उपयुक्ताः सन्ति इति प्रदर्शनेन संस्कृतस्य अभिवृद्धिः स्यात्, संस्कृतस्य उपादेयता वर्धेत। अतः अस्माभिः नूतनरीत्या संशोधनं कृत्वा नूतनरीत्या प्रचारः करणीयः। मया अधुना मीमांसा रूल्स् आफ् इण्टर्प्रिटेशन् इति पुस्तकस्य संस्कृतभाषान्तरसम्पादनं अथवा सारसङ्ग्रहस्य भाषान्तरसम्पादनं संस्कृतभाषायां प्रतिपादनस्य कार्यं क्रियमाणं वर्तते। अधुना श्री गुरुमङ्गलवैजयन्ती इति अन्यत् पुस्तकं सम्पादितं वर्तते। तत्र गुरूणां मङ्गलाष्टकस्य सङ्ग्रहः, अन्यत् तावत् कलियुगकल्पतरु इति ग्रन्थस्य विमोचनम् अधुनैव कतिपयमासेभ्यः पूर्वं सञ्जातं बृहत् पुस्तकम्। एतत्तु राघवेन्द्रस्वामिनां चरित्रात्मकम्। एतस्य ग्रन्थस्य कृते प्रधानमन्त्रिणां श्री मान्यमान्यानां श्री नरेन्द्र मोदी महोदयानां, वेङ्कटाचलय्य महाभागानां, रङ्गराजन् महाभागानां, मुरलीमनोहर जोशी महाभागानां च पूर्ववाचः वर्तन्ते। अनेन धन्योऽस्मि। एतादृशरीत्या अधुना
अहं मन्त्रालयक्षेत्रे अनेकान् ग्रन्थान् चरित्रात्मकग्रन्थान् संस्कृतकाव्यरूपेण लिखितवान् अस्मि। अहम् अधुना 88+ वयस्कः अस्मि। मया इतोप्यधिकतया कार्याणि कर्तुम् आरोग्यं गुरुः प्रददातु। भवन्तः सर्वेपि वेङ्कटेश्वरं प्रार्थयन्तु मह्यम् आरोग्यं प्रददातु। भगवान् धन्वन्तरी महोदयः, धन्वन्तरी महाभागः अनेकानि कार्याणां तत्र संयोजनं योजनं कृतं वर्तते। तत्सर्वमपि मया भवतु इति अहं सम्प्रार्थयामि। पुनः तावत् विद्यापीठस्य विश्वविद्यालयस्य जनानां कर्तव्यम् अस्माकं कुलाधिपतीनां गोपालस्वामी महाभागानाम् अंच प्रणामं निवेदयन् अस्माकं मित्रवर्याणां GSR कृष्णमूर्ति महाभागानां कृते अन्यानां ज्येष्ठानां च कृते मम कार्तज्ञभावं निवेदयन् विरमामि। संस्कृतं वर्धताम्। अस्माकं विश्वविद्यालयः इतोप्यधिकतया ख्यातो भवतु, इतोप्यधिकतया कार्यं करोतु। श्रीगुरुजनाः अनुगृह्णन्तु, मामपि आयुरारोग्येन अनुगृह्णन्तु इति सम्प्रार्थ्य विरमामि। इदानीं वयं सर्वे धन्याः। मुख्यातिथीनां तथा दीक्षान्तभाषणम् अस्माकं सर्वेषां कृते महत् प्रेरणादायकं विद्यते। अनन्तरं स्वर्णपदकयोग्यानां छात्राणाम् उपस्थापनं कुलसचिवाः के वेङ्कटनारायणराव महोदयाः स्वर्णपदकयोग्यानां छात्राणाम् उपस्थापनं तथा कुलाधिपति स्वर्णपदकोपस्थापनं कुर्वन्तु इति विनिवेद्यते। I request Kadiyam Venkatnarayana Rao, Registrar of National Sanskrit University, to present the candidates for the award of medals and prizes, which will be followed by presentation of Vice Chancellor's gold medals. छात्राः सर्वेपि संस्कारवन्तः सभामर्यादां पालयन्तु। कृपया आन्तं यावत् उपविश्य शृण्मः। अन्ते ये च स्थिताः सन्ति ते सर्वेपि उपविशन्तु। स्थित्वा मा पश्यन्तु, सर्वेपि उपविशन्तु इति सूचना विद्यते। छात्राः कृपया सर्वान् तत्र वदन्तु। ते सर्वेपि स्थित्वा द्रष्टुं न शक्नुवन्ति। कृपया उपविश्य सर्वेपि पश्यामः कार्यक्रमम्। माननीय कुलाधिपतः, अहं भवतां समक्षं 66 स्वर्णपदकानां प्रधानय 300 स्वर्णपदकबाजः स्नातकानां उपस्थापयामि। प्रारते एतान् पुरस्कारप्रदानेन सभाजयन्तु अत्र भवन्त इति। तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलाधिपतित्वेन अहं स्वर्णपदकादि पुरस्कारार्थं भवतः अनुमन्ये। सर्वप्रथम अमिता विक्रम KS, फर्स्ट रैंक इन आचार्य द्वैत वेदांत। श्री वनमाली रामानुज GR स्वामी गोल्ड मेडल, श्रीमती विजय लक्ष्मी एंड श्री रघुनाथ आचार्य गोल्ड मेडल, यूनिवर्सिटी गोल्ड मेडल, आचार्य टॉपर ऑल शास्त्रास कुलाधिपति स्वर्ण पदक। नेक्स्ट देव प्रसाद बी भट्ट, आचार्य अद्वैत वेदांत विभाग, श्रीमती शेषरत्नम एंड प्रोफेसर के दक्षिणामूर्ति गोल्ड मेडल, महामहोपाध्याय मदुलपल्ली माणिक शास्त्री गोल्ड मेडल, नीलम राजु वेंकट नरसिंहराव एंड नीलम राजु भानुमति प्योर गोल्ड मेडल, श्री अप्पय दीक्षितेंद्र कैश प्राइज ऑफ ₹5000 एंड यूनिवर्सिटी गोल्ड मेडल। देवी प्रसाद बी भट्ट, बंडारू नागसाई वैष्णवी, श्रीमती राजराजेश्वरी एंड महामहोपाध्याय
प्राचार्य सालक रघुनाथ शर्मा गोल्ड मेडल, महामहोपाध्याय वागीश ब्रह्मसी पेरी सूर्यनारायण शास्त्री जी कैश अवार्ड ऑफ ₹5,000, श्री SV नागेश्वर राव एंड श्रीमती पुष्पिलता मेमोरियल कैश प्राइज ऑफ ₹5,000. येदिद जानकी शास्त्री ओवरऑल इर्रेस्पेक्टिव शास्त्र, श्री सिद्धाचार्य गोल्ड मेडल, डॉक्टर अनंत सयनम अयंगार कैश प्राइज ऑफ ₹5,000, श्रीमती मेदी लीलावतम्मा गोल्ड मेडल, यूनिवर्सिटी गोल्ड मेडल. जय कृष्ण रॉय शिक्षा आचार्य विभाग, आचार्य रामानुज देवांत मेमोरियल गोल्ड मेडल, आचार्य चंद्रशेखर पांडे मेमोरियल कैश प्राइज, प्रोफेसर V मुरलीधर शर्मा युवा प्रतिभा मेमोरियल गोल्ड मेडल, यूनिवर्सिटी गोल्ड मेडल. मोनिका बहादुर डॉक्टर RN अरालिकट्टी एंडोमेंट कैश प्राइज 500, नवजीवन अवार्ड गोल्ड मेडल, यूनिवर्सिटी गोल्ड मेडल. यू उमा महादेवन आचार्य न्याय शास्त्र विभाग, SBT रामानुजाचार्य गोल्ड मेडल, महामहोपाध्याय मद्दुलपल्ली माणिक्य शास्त्री गोल्ड मेडल, यूनिवर्सिटी गोल्ड मेडल. मिस लक्ष्मी प्रसन्ना डी प्राक शास्त्री ओवरऑल, श्री आचार्य विनुवा भावे सर्वमंगल गोल्ड मेडल, डॉक्टर M अनंत सैनम अयंगार कैश प्राइज ऑफ ₹5,000. मिस सुनीता पृष्टि, श्रीमती SB वेंकटलक्ष्मी एंड श्री SBL नरसिम्हाचार्य गोल्ड मेडल एंड यूनिवर्सिटी गोल्ड मेडल. सुनीता पृष्टि. मिस अनगा MP ज्योतिषाचार्य वरमित्र प्रशिष्ट गोल्ड मेडल एंड यूनिवर्सिटी गोल्ड मेडल. अनगा MP. अजीत सिंह भगवान श्री स्वामीनारायण गोल्ड मेडल एंड यूनिवर्सिटी गोल्ड मेडल ऑफ वेदांता विभागा. नेक्स्ट किशोर पांडा अकेल विश्वेश्वरा एंड बालत्रिपुर सुंदरी प्यूर गोल्ड मेडल एंड यूनिवर्सिटी गोल्ड मेडल ऑफ वेद भाष्यम डिपार्टमेंट. नौका हेमसुंदर राव आचार्य ओवरऑल परफॉर्मेंस, श्री शंकर दयाल शर्मा गोल्ड मेडल एंड यूनिवर्सिटी गोल्ड मेडल. नेक्स्ट मिस्टर PTG शेषसाई अनुरुद्धा आचार्य बेस्ट एंड डायनेमिक स्टूडेंट ऑफ द ईयर, श्रीमती महालक्ष्मी बेस्ट एंड डायनेमिक स्टूडेंट गोल्ड मेडल. नारद मुनि धारदुबे आचार्य शास्त्री विभाग, श्रीमती कमलम्मा एंड श्री अच्युत देवराज भट्टर गोल्ड मेडल. नारद मुनि धारदुबे ऑफ साहित्य, श्री कमलम्मा एंड श्री अच्युत देवराज भट्टर गोल्ड मेडल. नेक्स्ट हर्षित पांडे आचार्य साहित्य, प्रोफेसर U शंकर भट्ट गोल्ड मेडल. हर्षित पांडे. नेक्स्ट मोहिनी नर्जिनारी PG डिप्लोमा इन योग विज्ञान, उत्तम योग साधक गोल्ड मेडल. मोहिनी नर्जिनारी. नेक्स्ट तिलोत्तम प्रधान व्याकरण शास्त्र, प्रोफेसर TS गंगाधरन मेमोरियल कैश प्राइज ऑफ ₹5,000. नेक्स्ट सत्य साधन त्रिपाठी वेद भाष्यम, वेंपल सत्यनारायण मूर्ति एंड सुबलक्ष्मी प्यूर गोल्ड मेडल. सत्यनारायण मूर्ति एंड सुबलक्ष्मी प्योर गोल्ड मेडल.
Next, Abhiram Bhaiju, Advait Vedanta Department, Brahmasi Goda Subramaniam Shastri Memorial, cash prize of rupees 5,000. Next, Chitkala, Advaita Vedanta Department, Dr. Akiraj Sundar Ramkrishna and Srimati Lakshmi Kumari, cash prize of rupees 3,000. Next, Gajul Sandhya, BA Honours, University Gold Medal. Next, Vedanta Manasa Tripura Sundari, BSc Computers, University Gold Medal. Manasa Tripura Sundari. Next, Tangelpalli Abhinaya, BSc Yoga, University Gold Medal. Tangelpalli Abhinaya, BSc Yoga, University Gold Medal. Next, Anirudh Bharadwaj, Acharya Siddhanta Jyotisha, University Gold Medal. Next, Tanushri Dhansana, Acharya Dharmashastra, University Gold Medal. Next, Tanushri Dhansana, Dharmashastra, University Gold Medal. Next, Asraf Alam Khan, Acharya Sankhya Yoga, University Gold Medal. Wait. Asraf Alam Khan, Sankhya Yoga, University Gold Medal. Next, Sagarika Sarkar, Acharya of Indian Knowledge System, University Gold Medal. Sagarika Sarkar, Indian Knowledge System, University Gold Medal. Next, Ketawat Sandhya Bhai, MA in Hindi, University Gold Medal. Ketawati Sandhya Bhai, MA in Hindi. Bonda Abhinayasri, MSc in Computer Science and Sanskrit Language, University Gold Medal. Next, Mandadapu Devi Prasanna, MSc in Yoga Therapy, University Gold Medal. MSc in Yoga Therapy, University Gold Medal to Devi Prasanna. धन्यवाद सर. અંતે अन्नपूर्णा खर व्याकरण विभागे डॉक्टर संतोष माझी मार्गदर्शने विद्यावारिधि उपाधिं प्राप्तवती. सर्वे उपाधिधारिणः स्वस्थाने उपविशन्तु. मान्याः सम्प्रति सम्मान्याः कुलपतयः जीएसआर कृष्णमूर्ति महोदयाः अनुशासनम् उपदिशन्तु इति सम्प्रार्थ्यन्ते. I beseech the Vice Chancellor, Professor Gullapalli Sri Ramakrishna Murthy, to bestow Anushasana to the newly graduate students. Degree holders of all the programs are advised to raise in their respective seats and follow Honorable Vice Chancellor's Anushasana. All the degree holders are instructed to repeat Pratijane after every Anushasana of our Honorable Vice Chancellor. सर्वे स्नातकाः
उपाधिभाजश्च उत्तिष्ठन्तु सर्वे उत्तिष्ठन्तु। आमेवम् उपदिशामि सत्यं वद धर्मं चर स्वाध्यायान् मा प्रमदः प्रतिजाने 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 इति कृपया वदन्तु छात्रा सर्वेपि। प्रतिजाने सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भूत्यैन प्रमदितव्यं स्वाध्याय प्रवचनाभ्यां न प्रमदितव्यं देवपितृकार्याभ्यां न प्रमदितव्यं। प्रतिजा मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि सेवितव्यानि नो इतराणि प्रतिजाने। एष आदेशः एष उपदेशः एवैषा वेदोपनिषत् एतदनुशासनम् एवम् उपासितव्यम् एवं चैतदुपास्यं शिवानस्तन्तु पन्थानः सर्वे स्नातकाः उपविशन्तु। सम्प्रति अध्यक्षीय भाषणं भविष्यति। मान्याः कुलाधिपतयः पद्मभूषण विरुद्धभाजः श्री श्री नीडामङ्गलं गोपालस्वामी महोदयाः अध्यक्षीय भाषणं कुर्वन्तु इति विनिवेदनम्। I now invite our Honorable Chancellor, Shri Needamangalam Gopalaswamy, IAS retired, a distinguished administrator, a dedicated patron of Sanskrit and Indian knowledge, and a Padma Bhushan अभिनन्दनं प्रकटीकरोमि। स्वकीयं शिक्षणं परिसमाप्य स्नातकविरुद्धं प्राप्तुं समागतेभ्यः हृदयङ्गमं सभाजनं वितनोमि। शिक्षणे उत्कर्षतां प्राप्य बिरुदानि तथा पारितोषिकानि प्राप्तवद्भ्यः विशिष्टानि अभिनन्दनानि। ते च भाविषु कार्यक्रमेषु विलसन्तु इति प्रार्थये। यत्र च उच्चतर शिक्षायाम् उद्योगे विश्वविद्यालयस्य समग्रदेशस्य वा यशः प्रसारयेयुः। मुख्यातिथिपदम् अलङ्कुर्वद्भ्यः श्री आचार्य श्री VR पञ्चमुखी महाभागेभ्यः दशकद्वयोपरि मैत्र्या सम्भावितेभ्यः अस्मान् प्रोत्साहयितुं स्नातकभाषणं प्रदत्तवद्भ्यः विशिष्टं स्वागतं तथा धन्यवादांश्च अर्पयामि। संस्कृतक्षेत्रे विशिष्य अस्मद्विश्वविद्यालयस्य कृते तेषां योगदानम् अधिकृत्य तेभ्यः हार्दिकं मान्यतां प्रकटयामि। तेषां कुलपतित्वेन अध्यक्षे तथा तन्मार्गदर्शने च राष्ट्रीयसंस्कृतविद्यापीठं 1998-2008 पर्यन्तकाले संस्कृतविज्ञानप्रदर्शिनीं समुद्भाव्य भारतीयज्ञानपरम्परायां गवेषणं प्रप्रथमं समारभत यदा तत्सद्योपि न प्रसिद्धिं गतः। संस्कृते तथा आर्थिकविद्यायां पारदर्शिनः एते संस्कृते विद्यमानानां विषयाणाम् आर्थिकविद्यायां तथा निर्वहणशास्त्रे विशिष्य श्रीमद्भगवद्गीतायां च अन्तर्विषयिणीं दृष्टिं प्रसारयन्। देशं तथा संस्कृतक्षेत्रं प्रति एतेषां सेवाम् अभिलक्ष्य एते पद्मश्री बिरुदेन विभूषिता इति महता प्रमोदस्य विषयः। विश्वविद्यालयस्य अतीतसंवत्सरस्य कार्यक्रमान् तथा परिपाटीश्च विश्लेष्टुं तथा
भावी कार्यक्रमाणां विनिवेदनाय च स्नातकोत्सवः एव उचितः समयः। विश्वविद्यालयोऽसौ स्वकीय शैक्षणिक उत्कर्षेण NAAC द्वारा A+ स्तरेण विभूषितः। 20-तमवत्सरीयायाः राष्ट्रियशिक्षानीतेः उद्देश्यानि सफलीकर्तुं प्रतिज्ञा अनेन विश्वविद्यालयेन कृता। राष्ट्रियशिक्षणनीतौ दृष्टिं प्रसार्य अयं विश्वविद्यालयः द्वितापाठ्यक्रमं तथा शिक्षाशास्त्रेण शास्त्रान्तराणि सम्मील्य नूतनपाठ्यक्रमांश्च आरभत। संस्कृतशिक्षणे अधिकान् छात्रान् समावर्जयितुं प्राक् शास्त्रीस्तरे नूतना संघटना एका कृता अस्ति। आधुनिकविषयान् पारम्परिकशास्त्रैः साकं बोधनाय पाठ्यक्रमाः नूतनतया परिवर्तिताः। तिरुपतिनगरस्थानां बालान् समावर्ज्य संस्कृतबोधनाय आरब्धानि बालकेन्द्राणि इदानीमपि प्रचलन्ति। अस्माकं विश्वविद्यालये शास्त्रार्थपरिषद् इति परिषद्द्वारा विशिष्टविदुषां प्रभाषणैः तथा छात्राणां स्पर्धाभिश्च ज्ञानवृद्ध्यर्थं काचन प्रणाली पुनः आरब्धा इति महता मोदस्य विषयः। एतद्विहाय पाठ्यातिरिक्तकार्यक्रमाः केलनादिपरिपाट्यश्च समुकल्पिताः। कृत्रिमबुद्धिविषये तथा यान्त्रिकविषये च इदानीम् अभिजायमानाः अभिवृद्धिः वयं सर्वे जानीमः। कृत्रिमबुद्धिविषये स्वकीयविकासपरिकल्पने अस्माकं प्रधानमन्त्रिमहोदयैः आमन्त्रणं कृतमस्ति। भारतीयज्ञानपरम्परायाम् इदानीम् अधिकतया स्वारस्यं प्रकटीकुर्वन्ति। अग्रेसरेण अस्माकं विश्वविद्यालयेन एताः अभिवृद्धिः अधिकृत्य केवलं ज्ञानेन न अलम्, अपि च नूतनाभिवृद्धौ भागग्रहणं कर्तव्यम्। अस्माकं सङ्गणकविभागः समुचितैः विद्वद्भिः युक्तः, एवञ्च संस्कृताध्यापकैः तथा सङ्गणकविभागेन च परस्परसम्भावनेन नूतनाभिवृद्धिषु सोपानविधानाय प्रयत्नः कर्तव्यः। संस्कृतशिक्षणे प्रथमस्थाने गण्यमानः अस्माकं विश्वविद्यालयः संस्कृतोपयोगे अथवा संस्कृतमुपयुज्य क्रियमाणेषु अभिवृद्धिप्रयत्नेषु पृष्ठे न भवितुम् अर्हति। अस्माकं विश्वविद्यालयस्य मुख्यातिथिवर्याः श्री VR पञ्चमुखी महाभागाः तथा प्राक्तनछात्रत्वेन प्रथिता अवधानकलाविद्वांसः तत्कलोद्धारणाय कृतभूरिपरिश्रमाः डॉक्टर मागुल नागपणिशर्मा इति विद्वद्वयस्य सेवा अभिनन्दिता पद्मश्री बिरुदेन तौ च विभूषितौ इति अस्माकं गौरवप्रदविषयः। भवतां जीवनोत्कर्षता प्राप्त्यै एतद् विद्वद्वयं निदर्शनरूपेण स्वीकुर्वन्तु इति विनिवेदयामि। अस्मिन् धन्ये माननीये च महोत्सवे अस्माभिः अस्माकं विश्वविद्यालयं न केवलं विश्वविद्यालयत्वेन अपि च राष्ट्रे श्रेष्ठविद्यालयत्वेन स्थानप्राप्त्यर्थं प्रतिज्ञा स्वीकर्तव्या। भवतां भावी शुभमयं भवतु इति कामये। सर्वे भवन्तु सुखिनः, सर्वे भवन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। जयतु भारतं, जयति संस्कृतम्। सर्वे छात्राः ये स्नातकाः सन्ति भवन्तः स्वस्वस्थाने उपविशन्तु, अनुशासनस्य नियमान् परिपालयन्तु। भवन्तः इतस्ततः गच्छन्ति चेत् सः क्लेशः भवति। दीक्षान्त समारोह पर्यन्तं भवन्तः अत्र उपविशन्तु। इदानीं मुख्यातिथीनां सम्माननं। मान्याः मुख्यातिथयः आभासीयपटले वर्तन्ते, अतः तेषां सम्माननं यथासमयं भविष्यति इति सूच्यते। परन्तु माननीयाः कुलाधिपतिमहोदयाः दीक्षा करिष्यन्ति।
इदानीं कुलपतिमहोदयानाम् अनुरुन्धे अस्माकं कुलाधिपतिमहोदयानां सम्मानयितुम् I request Honorable Vice Chancellor Professor Gullapalli Sri Ramakrishna Murthy to felicitate Honorable Chancellor Sri Needamangalam Gopalaswamy. ये अस्माकम् अतिथयः स्नातकाः छात्राः इतस्ततः भ्रमन्ति स्वस्वस्थाने उपविशन्तु। इदानीम् अग्रेपि कार्यक्रमः अस्ति, भवन्तः पश्यन्तु। अनुशासन नियमान् परिपालयन्तु। अग्रे अस्माकं मान्याः कुलाधिपतयः विनिवेद्यन्ते। कृपया राष्ट्रीय संस्कृत विश्वविद्यालयेन प्रकाशितानां ग्रन्थानां लोकार्पणं कुर्वन्तु इति। I beseech Honorable Chancellor Sri Needamangalam Gopalaswamy to release the books published by National Sanskrit University. As part of this prestigious occasion, we take immense pride in releasing the following significant publications that contribute to the academic and research excellence of our university. The first one is Siddhanta Chintamani, a remarkable publication under the Sri Ramanuja project funded by Ministry of Culture, Government of India. It is authored by Sri Shurapanam Srinivasacharya and edited by Professor K.E. Devanathan, Department of Vishishtadvaita Vedanta, National Sanskrit University, Tirupati. In his absence, Professor C. Ranganathan, Department of Sahitya, and also the coordinator of the project would take the publications on the dais. सिद्धान्तमणि चिन्तामणि ग्रन्थस्य लोकार्पणम् इदानीं चलति। अस्य सम्पादकाः आचार्याः के देवनाथन् महोदयः वर्तन्ते। अग्रे महस्विनी पत्रिकायाः लोकार्पणम्। The next publication is of Mahaswini, the University Research Journal, from August to December 2024. A compilation of profound research contributions fostering scholarly discourse. It is edited by Professor Shivaram Bhatt, Department of Research and Publication, National Sanskrit University, Tirupati. I request Professor Shivaram Bhatt to come over to the dais. In his absence, Professor Surya Narayana is requested to come over to the dais. Professor K. Surya Narayana Mahodaya. अग्रे अस्माकं विश्वविद्यालयस्य शिवबालराम पञ्चाङ्गस्य प्रकाशनं लोकार्पणं भविष्यति। The next publication is Shivabala Panchangam, an authoritative almanac meticulously prepared by the Department of Jyotisha of National Sanskrit University, Tirupati, upholding the rich tradition of Indian astronomical and astrological sciences. I request the head of the department to come over to the dais. इदानीं डॉक्टर कृष्णेश्वर झा महोदयान् The सम्प्रार्थयन्ति। Dean of Veda Vedangas would शिवराम बाल be पञ्चाङ्गस्य felicitated for this. प्राप्नुवन्तु। पञ्चाङ्गस्य प्रकाशनं प्रथमवारम् अस्माकं विश्वविद्यालयद्वारा सम्पन्नतां याति। अग्रे अस्माकं सेमुषी पत्रिकायाः लोकार्पणं भविष्यति।
Semushi, the university newsletter for the period of July to December 2024, showcasing the university's academic research and institutional milestones over the past 6 months. It is edited by Dr. Somnath Das, Associate Professor, Department of Research and Publication, National Sanskrit University, Tirupati. I request him to come over to the dais. इदानीं शेमुषी पत्रिकायाः विश्वविद्यालय पत्रिकायाः लोकार्पणं डॉक्टर सोमनाथ दास तस्या पत्रिकायाः सम्पादकाः तान् अनुरुन्धे भवन्तः वेदिकायाम् आगच्छन्तु, प्रतिं प्राप्नुवन्तु। अग्रे अस्माकं ब्रह्मशब्दार्थविचारः इति रामानुज प्रोजेक्ट द्वारा प्रकाशितं वर्तते। तस्य पुस्तकस्य सम्पादकः प्रोफेसर् आचार्य के देवनाथन् महोदयाः वर्तन्ते। ते सन्ति। इदानीं तस्य पुस्तकस्य लोकार्पणं भविष्यति। अस्माकं श्रीरङ्गनाथन् महोदयाः न प्रार्थना वर्तते, भवन्तः पुस्तकस्य प्रतिं प्राप्नुवन्तु। The next publication is Brahma Shabdartha Vicharaha, a scholarly publication under the Sri Ramanuja project funded by Government of India. It is edited by Professor K.E. Devanathan, Department of Vishishtadvaita Vedanta, National Sanskrit University, Tirupati, and he is also the director of Sri Ramanuja project. In his absence, Professor Sri Ranganathan would be facilitated. दृक् पंचांगम इति प्रसिद्धस्य पंचांगस्य निर्माता भवति श्री तुकाराम महोदयः। तेषां पंचांगस्य उन्मोचनं कुर्वन्तु इति कुलाधिपतिन् अनुरुन्धे। The next one is Tukaram Panchanga, a significant work on traditional astronomical and astrological calculations, prepared by Tukaram, a proud alumnus of Tirupati. तेषां सम्पादकान् अनुरुन्धे भवन्तः आगत्य वेदिकां पंचांगस्य प्रतिं प्राप्नुवन्तु एवं सम्मानं प्राप्नुवन्तु। These publications stand as a testament to the university's dedication to knowledge, tradition, and academic rigor. We extend our heartfelt congratulations to all the scholars, editors, and contributors involved in these remarkable works. मान्याः कुलाधिपतयः विनिवेद्यन् मान्याः कुलाधिपतयः विनिवेद्यन्ते, कृपया दीक्षांत समारोहस्य समापनम् उद्घोषयन्तु इति। I beseech Honorable Chancellor to declare the closing of the 4th convocation. अहम राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलाधिपतित्वेन दीक्षांत समारोहस्य समाप्तिम् उद्घोषयामि। सम्प्रति राष्ट्रगानाय सर्वे उत्तिष्ठन्तु इति प्रार्थना।
We will conclude the fourth convocation with the national anthem. पंजाब सिंध गुजरात मराठा द्राविड उत्कल बंगा विंध्य हिमाचल यमुना गंगा उच्चल जलधि तरंगा तव शुभ नामे जागे तव शुभ आशीष मागे गाहे तव जय गाथा जन गण मंगलदायक जय हे भारत भाग्य विधाता जय हे जय हे जय हे जय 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 हे महती प्रेक्षागारे सभावेदिकातः शोभायात्रा निर्गत. Our Honorable Idai Vice Mr. Chancellor is pleased with the convocation proceedings. As part of tradition, tomorrow he has declared the university closed holiday. Thank you all. शैक्षिक शोभायात्रे सर्वे उत्तिष्ठन्तु. I request all of you to stand. The academic procession leaves Mahati Auditorium, so all are requested to stay in their respective places till the procession leaves the auditorium. Gachat.